युक्ता यातयामं वेदमानीययो भुवि अध्यापयत्कण्वमुख्यान् तस्मै वेदात्मने नमः। श्रीमहासवित्रे नमः। इन्द्रघोषस्त्वावसोभिः पुरस्तात्पातु प्रचेतास्त्वा रुद्रैः पश्चात्पातु मनोजवास्त्वा पितृभिर्दक्षिणतः पातु विश्वकर्मा त्वादित्यैरुत्तरतः पातु इदमहं तप्तं वार्बाहिर्धा यज्ञान्निःसृजामि सिग्गह्यासि स्वाहा सिग्गह्यस्यादित्यवनिः स्वाहा सिग्गह्यासि ब्रह्मवनिः क्षत्रवनिः स्वाहा सिग्गह्यासि सुप्रजावनीरायस्पोषवनिः स्वाहा सिग्गह्यस्यावाह देवान्यजामानाय स्वाहा भूतेभ्यस्त्वा ध्रुवोऽसि पृथिवीन्द्रग्गः ध्रुवक्षिदस्यन्तरिक्षन्द्रग्गः अच्युतक्षिदासि दिवन्द्रग्गः अग्नेर्भस्मास्यग्नेः पुरीशमसि युञ्जते मना उत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चिताः विहोत्रा आदधे वयुना विदेक इन्महे देवस्या सवितुः परिष्टुतिः इदं विष्णुर्विचक्रमे त्रेधा निदाधे पदम् समोर्हवस्य पाग्यसुरे स्वाहा इरावती धेनुमतिः भूतग्सूयवसिनी मनवेदशस्या व्यस्कभ्नारोदासी विष्ण एते दाधर्था पृथिवीमभितो मयोघैः स्वाहा। ॐ